भवे नादि भवे भवस्वमा भवोद्भवाय नमः ओम नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च रामलिंगेश्वर स्वामिने नमः क्षीरेण स्नापयामि श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो स्थलाय नमो बलप्रवधनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय करंट वैन तत्रास्त्रवयामि गोत्रापच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः अघोरेभ्यो घोरेभ्यो घोरघोरत्रेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रः मधुज्योरस्तु नः पिता मधुमान् लोकनस्पतिर्मधुमान् अस्तु सूर्यः नाभिर्गावो वन्द्रः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वैशाखयोगस्तानपूर्वे प्रार्थना महेरणाय चक्षसे योगशिवतमोर्धस्य भार्य देहनः श्रुतेन मानवः तस्माय देवहस्पते मधुमान्मदाभ्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो